ओम स्फटिकरजितवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। यः कुलक्रमेष्ठिः पंचावस्था समन्विता कुलक्रमेष्ठिः इत्यस्य वर्णनं जातम्। इदानीं तदनन्तरं बुभुक्षोः आसीत्। बुभुक्षोः शिष्यस्य दीक्षा कथं करणीयं, तदनन्तरम् अभिषेक विधानं दीक्षायाः दीक्षानन्तर उद्दिष्टं साधकाचार्ययोर अभिषेकम् अपि आह। स्वकीय आज्ञां वितरेत् स्वक्रियाकरणं प्रति। इतः तावत् वैदिकेषु यथा भवति मम हृदयं व्रतं ते ददामि इत्यादवत् आगमिकाः अपि स्वकार्यक्रियाकरणं प्रति स्व आज्ञां च वितरेत्। गुरोराज्ञापितः एव सर्वं करणीयं भवति। अतएव अस्य दीक्षायाः अनन्तरं गुरुः स्वाज्ञां वितरेत्। मम ध्वनिः श्रूयते? श्रूयते स्वामी चरण श्रूयते। अत्र अभिषेक इति पदस्य पारमार्थिकं अभिषेकः कीदृशं भवति? स एव पूर्णै चक्षुरादि सर्वादौ गुरुणा किं करणीयं? प्रत्येकं तस्य सार्वात्म्यं यतत् पुरा अष्टकं यत् प्रोक्तं तत्सर्वं स्वात्मभावेन पश्यन् तां वृत्तिम् आत्मगां वृत्तिं चक्षुरादौ संक्रमयेत् यत्र यत्रेन्द्रिये गुरुः स एव पूर्णैः कलशैरभिषेकः परस्मृतः। तत्र शिवदृष्टिम् उत्पाद्य शिष्यस्य यं कमपि अङ्गं गुरुः तादृशेन चक्षुषा शिवचक्षुषा पश्यति चक्षुरादौ संक्रमयेत् स एव पूर्णैः कलशैः अभिषेकः परः अभिषेकः स्मृतः। तत्र बिना बाह्यैः अपि इत्युक्तं। वीरावली भैरवे बाह्य अनुष्ठान वेदी यः आसीत् कलशादि और यंत्रादौ शिष्यम् उपावेश्य खारीतोयपूर्ण कलशेन अभिमन्त्रितेन तत्र यत् साधारणेषु प्रचलितासु पद्धतिषु एभ्यः यत् आई पल्लवित इत्यादिवत् 20,000 मन्त्रेभ्यः पूर्णमण्डलाक्षरमन्त्रेभ्यः शिष्यः अभिषिच्यते। तत् सर्वम् अकृत्वापि केवलं शिवदृष्ट्या अवलोकनेन अर्थात् गुरुणा अनुग्रहीतः शिष्यः अपि अभिषिक्तः मन्यते। सद्येव तु भोगेप्सोर्योगात् सिद्धतमो गुरुः कुर्यात् सद्यस्तथाभीष्टं फलदं वेददीक्षणम्। तो एवं सिद्धतमा गुरु भोगेप्सो या भोगेप्सो योगात् सिद्धतमो गुरुः कुर्यात्। यः सद्यः भोगम् इच्छति तस्मै सः योगस्य सिद्धतमं गुरुं कुर्यात् वृणुयात् सद्यस्तथाभीष्टं फलं वेददीक्षणं। तस्य वेददीक्षायाः अनन्तरं
सद्यः तस्य फलं भवति। ये चक्राधारादीनां भेदनमेव अत्र वेददीक्षा इत्यनेन प्रोक्तम्। वेददीक्षायाः माहात्म्यं पुरापि एकवारम् आगतः। यत् वेददीक्षां विना गुरुः शिष्यश्च उभयोः निरयनिपातः भवति। उभौ नरके शिष्यस्य चक्रसंभेद प्रत्ययो जायते ध्रुवः इत्यादि यदभिप्रायेण आत्मानं मणिमाश्रित्य शक्तिं न्यसेत् तु हेरुकं पाशविश्लेषकरणं वेद इत्यभिसंज्ञितम्। अत्र अग्रे बहुविधाः वेदप्रकाराः सन्ति। तेषु एकः पाशविश्लेषकरण भवति। तत्र हेरुकम् आत्मनः मणिम् आश्रित्य तत्र हेरुकं शक्तिं न्यसेत। हेरुक नाम पटुक इत्यस्य पर्यायः भवति। हेरुकम् इति बौद्धतन्त्रेषु एव हेरुकम् इति उच्यते। हेरुकः अस्मदादीनां तन्त्रे हेतुकः तकारः इति भवति। हेतुकं पूर्वपीठेतु आग्नेयां त्रिपुरान्तकम् इत्यादिवत् भैरवेषु अष्टभैरवेषु बटुकेषु हेतुकम् इति भवति। आत्मानं मणिमाश्रित्य मन्ये वज्राचार्यस्य वज्रयानस्य कश्चित् श्लोकः वज्रयानतन्त्रेभ्यः आहृत्य उपन्यस्तं वर्तते। पाशविश्लेषणकरणं वेदः इत्यभिसंज्ञितम्। इत्यादि उक्तं। तदेव वेददीक्षा च बहुधा तत्र तत्र निरूपिता सा चाभ्यासवता कार्या येन ऊर्ध्वोर्ध्वप्रवेशतः। यस्य वेददीक्षायाः अधिकारः वर्तते, अभ्यासः वर्तते, अभ्यसेन भ्रशम् अभ्यस्तं तेनैव वेददीक्षा कार्या येन प्रवेशः भवति शिष्यस्य। अत एव वेददीक्षा केवलेन यः वेददीक्षायां पारंगतः येन सम्यक् अभ्यस्तं तेनैव करणीयम्। शिष्यस्य चक्रसंभेदप्रत्ययो जायते ध्रुवः। शिष्यस्य चक्रसंभेदप्रत्यय तत्र मूलादि यद्वा कंद ऋत तालु हृद कंठ तालु आज्ञा इत्यादि चक्राणां भेदः भवति वेददीक्षया। एवं विधेन से किं स्यात्? त्वनेन दीक्षया वेददीक्षया शिष्यस्य किं स्येत्स्यति? अन्यथा पुनरुर्ध्वोर्ध्वप्रवेशाभावे विघ्नादिभाजनं भवेत् यदागमः। यदि शिष्यः ऊर्ध्वोर्ध्वचक्रेषु न प्रविशति अर्थात दीक्षाया अनन्तरं स किं भविष्यति? तस्य बहवः विघ्नाः जायन्ते। यदि दीक्षाया अनन्तरं वेददीक्षा न भवति तदनन्तरं तस्य वेददीक्षा समयाचारे मूलाधाराम्बुजारूढ़ मूला किं बोलते ब्रह्मग्रंथि विभेदिनी मणिपुराण ग्रंथि विभेदिनी आज्ञा चक्रांतरालसा रुद्रग्रंथि ग्रंथित्रय भेदनम एव अत्र भेदनम एव वेद दीक्षा इति पदेन केचित् स्वतंत्रेषु सूचितं। श्रीमालायां चोदिताः श्रीमालानां तंत्रे लिखितं यद् ऊर्ध्वचक्रदशालाभे पिशाचाः वेश एव सा। ऊर्ध्वचक्रदशायाः ऊर्ध्वोर्ध्वचक्रेषु अर्थात् ऊर्ध्वचक्राणां दशाया यदि तत्र एतेषां वेदक्रमेण ऊर्ध्वोर्ध्वचक्रेषु प्रवेशः न भवति तर्हि किं भवति? पिशाचावेशः भवति। पिशाचाः ऊर्ध्वोर्ध्वा भवन्ति शुद्धध्वेषु। यदि शुद्धध्वनां शोधनेन उपरि उपरि वेदः न भवति तर्हि पिशाचाः भवन्ति। रुद्रादि कालाग्न्यादि रुद्रान्ता पिशाचाः परिकीर्तिता। रुद्र इत्यस्य अधस्तात् ये पुरा रुद्र इति भुवनस्य वर्णनम् अस्माभिः कृतं ते पिशाचा इति उच्यन्ते। पिशाचाः भवन्ति तो तेषाम् आवेशः जायते। अतएव मंत्रादिदीक्षाया अनन्तरं गुरुणा वेददीक्षा अवश्यमेव करणीयम्। यदुक्तं तत्र श्रीमाला शास्त्रे श्रीमाला तंत्रे अधोवस्था यदा ऊर्ध्वं संक्रमन्ति परानने सैव मोक्षपदावस्था शैव ज्ञानस्य भाजनम्। यदानीम् ऊर्ध्वमुखी शक्तिः भवति दीक्षायाः अनन्तरं यदानीं शक्तिः ऊर्ध्वमुखी भवति ऊर्ध्वं गच्छति सा एव मोक्षपदावस्था सैव ज्ञानस्य भाजनम्।
किंतु यदि ऊर्ध्वचक्र गतावस्था यदाधः संभवन्ति च ऊर्ध्वचक्र अवस्था इदानीम् अधोधः चक्रेषु यदि निपतन्ति शक्तिः तदा पैशाच आवेशः सवै विघ्नस्य कारणं तदानीं पिशाचेभ्यः आविष्यते। तो पिशाचाः बहु विघ्नम् उत्पादयन्ति। बहुधा इत्युक्तं निरूपयति। मंत्रनाद बिंदु शक्ति भुजंगम अपरात्मिका षोढ़ा श्री गौहरे वेद दीक्षोक्ता परमेशिना। श्री गौहर इति शास्त्रे दिवाकर जी सन्ति। दिवाकर स्वामी चरण अस्मि अस्मि। अच्छा, तो वेद दीक्षा षड्विधा वेद दीक्षा एतावता श्रीमाला शास्त्रस्य निरूपणम् आसीत्। इतः परं कश्चित् अनेन ये किं नाम जयरथेन यः श्लोकः उद्धृतं तत् बौद्धतन्त्रेभ्यः वज्रयानतन्त्रात् आत्मानं मणिमाश्रित्य ये ओम मणिपद्मे ओम इत्यादि यत् बौद्धाः मन्त्रं जपन्ति शक्तिं न्यसेत् तु हेरुकं तत्र हेरुक शक्तिं न्यसेत् अस्य वेदस्य पार्श्वविश्लेषकरणम् इति वेदः अस्य नाम भवति। मंत्रनाद मंत्रः द्वितीयः नादः तृतीयः बिंदुः चतुर्थः शक्तिः पंचमः भुजंगः भुजंगमः और षष्ठः परात्मिका एवं षड्विधः वेदः श्री गौहर शास्त्रे परमेशिना प्रोक्तम्। मंत्रवेदं तु नादाख्यं बिंदुवेदमतः परं शाक्तं भुजंगवेदं तु परं षष्ठमदारदम्। वेदः श्री गौहर शास्त्रे परमेष्टिना प्रोक्तम्। षोढ़ा वै वेदबोधेन अध्वानं शोधयेत् प्रिय। तो एभ्यः षड्विध वेदस्य बोधेन अध्वानम् अर्थात षडध्व प्रकाशात् विमर्शाध्व इति षड्विधम् अर्थं शोधयेत् अध्वशोधनं कुर्यात्। तत्तत्यमेव ग्रन्थम् अर्थतः शब्दतश्च पठति। तो तत्र यह श्री कस्मिन् शास्त्रे श्री गौहर शास्त्रे यत् प्रोक्तं तमेव इदानीं शब्दतः अर्थतः शब्दतश्च पठति यथावत् अनुद्यते और तस्य अर्थः अपि दीयते। ज्वालाकुलं श्वशास्त्रोक्तं चक्रमष्टारकादिकं ध्यात्वा तेनास्य हृतचक्रवेदना मंत्रवेदनम्। इदानीं षड्विध वेदेषु मंत्रवेदः कथं भवति। ज्वालाकुलं श्वशास्त्रोक्तं श्वशास्त्रे यत् ज्वालाकुलं ध्यात्वा ज्वालायाः ज्वालाकुलं ज्वालायाः तत्र कुलं ध्यात्वा स्वशास्त्रोक्तं चक्रमष्टारकादिकं हृदयस्य अष्टदल यत् हृदयं भवति अष्टचक्रं तं ध्यात्वा तेन अस्य हृच्चक्रवेदनात् तेन हृदय अनाथ चक्रस्य वेदनात् मंत्रवेदनं भवति। तस्य अपरा पद्धतिः वर्तते ज्वालाकुलं ततो ध्यात्वा तदनन्तरं ज्वालाकुलं ज्वालायाः कुलं भवति ज्वालामालिन्याः ततो ध्यात्वा अष्टारं चक्रम् ज्वालां ध्यात्वा तस्य अभ्यन्तरे अष्टारपद्मम् अष्टदलं विचिन्त्य तस्य अभ्यन्तरे द्वादशारं विचिन्त्य वापि स्वशास्त्र विधियोगतः स्वशास्त्रे यथा प्रोक्तं साधारणतया अस्माकं या विद्या भवति तत्र हकारेण सूर्यमंडलं चिन्त्यते सकारेण सकारेण भवति चंद्रमंडलं षोडशकलात्मकं रकारेण वह्निमंडलं दशकलात्मकं तस्य अभ्यन्तरे अष्टदलं संचिन्त्य तत्र शास्त्रविधियोगतः परचित्तं वेदनीयं मंत्रवेद उदाहरता। अनेन शिष्यस्य शिशोः चित्तस्य वेदं कृत्वा तत्र अस्य मंत्रवेद इति नाम भवति। एतदेव क्रमान्तरेणापि आह तंत्रालोकः संग्रहग्रन्थः वर्तते। ग्रन्थान्तरेभ्यः नाना विधेषु तंत्रेषु कस्य अस्य विषये किं लिखितं तत्सर्वं ततः संगृह्य एकस्मिन्नेव स्थाने अनेन माहेश्वराभिनवगुप्तेन
संगृहीतम्। एतदेव क्रमान्तरेणापि आह आकारं नवधा देहे न्यस्य संक्रमयेत् ततः न्यासयोगेन शिष्याय दीप्यमानं महर्चिषं पाशस्तोभा ततस्तस्य परतत्वे तु योजनम् इति दीक्षोत्तरे दृष्टो विधिर्मे शंभुनोदितः। तो एतदेव एतदेव नाम वेद मंत्रवेदः मंत्रवेदः प्रकारान्तरेण आकारं नवधा देहे अस्य आकारं स्वकीये नवरंध्र रूपे देहे आकारं विचिन्त्य आकारस्य न्यस्यं कृता आ इति न्यस्य संक्रमयेत् तदनन्तरं तस्य संक्रमणं कुर्यात् ऊर्ध्वोर्ध्वचक्रेषु एवं न्यासयोगेन दीप्यमानं महार्चिषं शिष्यं पाशस्य तस्य पाशस्तोभात् ततस्तस्य परतत्वे नियोजनं भवति। अस्य नाम मंत्रदीक्षाया मंत्रवेदस्यैव अपरः पर्यायः इति दीक्षोत्तरे दृष्टो विधिर्मे शंभुनोदितः। नादोच्चारेण नादाख्य सृष्टिक्रमनियोगतः नादेन वेदये चित्तं नादवेद उदीरितः। ये प्रकारान्तरेण क्रमान्तरेण अस्मिन् एकचत्वारिंशत्तमे श्लोके वेद एव मंत्रवेद एव तावत् प्रोक्तम्। नादः भवति सृष्टिः नादोच्चारेणेन महार्चिषम् इत्यनेन पाशस्तोभनेन सामर्थ्यं दर्शितम्। नवधा दीप्यमानं महार्चिषम् इत्यनेन पाशस्तोभने पाशस्य अवनोदने सामर्थ्यं दर्शितं। नादोच्चारेण इति नादशब्देन दीर्घात्म नादबीजं तत्र आकारः यत् प्रोक्तं तत् दीर्घात्मा नादशब्द एव नाद एव और नाद दीर्घात्म नादबीजं सृष्टीति नादिफान्त लक्षणा। नादेन इति अनचक कलात्मना स्वयं उच्चरद रूपेण नाद इति पदेन अनचक स्वरव्यंजन अनचक हलात्मक अत्र कलात्मक इति पाठभेदः वर्तते। अनचक हलात्मक यस्मिन् अच अपि नास्ति स्वराः न सन्ति हल अर्थात व्यंजनानि न सन्ति तादृशेन नादेन स्वयं यत् स्वरसतोपि विना प्रयत्नं यत् स्वयं उच्चरति तद्भवति नादः। तदुक्तं नादं दीर्घं समुच्चार्य नादं नादे समाक्रमेत् स्वशिष्यं स्वनादं नाद शिष्यनादे समाक्रमेत् नादिफान्तं समुच्चार्य वर्णाध्वानं विशोधयेत्। नादिफान्तं समुच्चार्य संपूर्णं नरिरिलिथ च दहिणौ इति फकारान्तं समुच्चार्य वर्णाध्वानं विशोधयेत्। वर्णाध्वनां शोधनं कुर्यात्। वर्णाध्वानं विशोधयेत्। नादेन वेदयेत् देवी नादवेद उदारतः। बिंदुवेदः ये मंत्रवेदः सम्यक् अधिगतम्। जी स्वामी जी। और नादवेदः अष्टविधः वेदः वर्तते तत्र नादवेदः द्वितीयः व्याख्यातम्। बिंदुस्थानगतं चित्तं भ्रूमध्यपथ संस्थितं हृल्लक्ष्ये वा महेशानि बिंदुं ज्वालाकुलप्रभ तेन संभूतयेत् साध्यं बिंद्वाख्योऽयं कीर्तितः। वेद नादवेदम् उक्त्वा बिंदुवेदः इत्यादिम् उच्यते। बिंदुस्थानगतं चित्तं चित्तं बिंदुस्थाने भवति। बिंदुः बिंदुस्थाने स्थानगतं चित्तं भ्रूमध्यपथ संस्थितं भ्रुवोर्मध्ये यत् आज्ञाचक्रे चित्तस्य स्थानं भवति तत्र स्थितं चित्तं हृल्लक्ष्ये वा वैकल्पिकेन केषाञ्चित् मते हृदये अनाथचक्रे भवति। बिन्दुं ज्वालाकुलप्रभं ज्वालाभिः ज्वालासदृशं ज्वाल्यमानं बिन्दुं विचिन्त्य सम्बोधयेत् साध्यं शिशु यस्य वेददीक्षा भवति तं तेन बिन्दुना सम्बोध्य
संबोधयेत् साध्यम् अर्थात अस्य चित्तवेद इत्यपि दीक्षा अस्य पर्यायः अन्यत्र तन्त्रान्तरेषु भवति। तेन संबोधयेत् साध्यं बिन्द्वाख्योऽयं प्रकीर्तितः। बिन्दुवेदाख्य दीक्षा ईदृशी भवति। ये अधिगतं बिन्दुवेदः जी नादवेदः बिन्दुवेदः इदानीं शक्तिवेदः। शाक्तं शक्तिमधुच्चाराद् गन्धोच्चारेण सुन्दरी शृङ्गाटकासनस्थं तु कुटिलं कुण्डलाकृतिम् अनुच्चारेण चोच्चार्य बोधयेत् निखिलं जगत्। भ्रूमध्ये हृदये वाथ कंदे वा बिंदु भावना। तत्र जयरथस्य टीकायां ये तंत्रांतरात् शिष्यं तंत्रांतरात् अपरापि युक्तिः तत्र दीयते। भ्रूमध्ये हृदये वाथ कंदे वा बिंदु भावना। ज्वाज्वल्यमान यद् बिन्दुः ज्वाल किमासीत् ज्वालाकुलं यद् ज्वालाकुलं चित्तम् आसीत् तत् भ्रूमध्ये हृदये कंदे वा। अत्र कंदः मूलाधारे अपि चित्तं भावयितुं शक्यते। तत्र बिन्दुर्भावनात् शिष्यचित्तम् आविश्य और तत्र बिन्दुभेदेन वेदयेत् इति तु यच्च गुरुर्मत्तगन्धसङ्कोचनाद् उत्प्लवते अतिभीमः इति दृशा गन्धस्य मत्तगन्धस्य निष्पीडनादि उपनतेन चोर्ध्वं चारेण मध्यशक्तेः शक्तेः द्वादशान्त अवस्थिते शिवात्मनि शक्तिमति उच्चैः चरण सामरस्यमासाद्य जन्माधारे जन्माधारः विशुद्ध जन्माधारः भवति। अस्य किं नाम विशुद्ध स्वाधिष्ठानचक्रं जन्माधारे उदितत्वात् जननस्य जननेन्द्रियस्य आधारे भवति। तो मत्तगन्ध मूलाधारे निष्पीडनादि युक्तिबलोपनतेन। मूलाधारे एका युक्तिर्भवति मूलबन्ध इति नामधेयः। मूलबन्धः और अपरः भवति निष्पीडनादि युक्ति। तत्र निष्पीडनम् एव प्रायशः मूलबन्ध एव तावत् अभ्यस्यते। तेन शक्तिम् ऊर्ध्वं नीत्वा विशुद्धिचक्रे प्रापयित्वा शृङ्गाटके षट्कोणे वा प्राणशक्त्या भेदितया कुण्डलाकृतिं कुटिलम् अनच्कम् अनुच्चारेण उच्चार्य स्वयं उच्चार प्रयत्ननिरपेक्षतया स्वपरयोः स्वारसिके एव उच्चारे अवधार्य निखिलमपि जगद्वेदयेत्। यः एवं कर्तुं शक्नोति स मूलाधारे स्वकुण्डलिनीं यदानीं भावयति प्राणशक्ति अभिन्ना या कुण्डलाकृतिः कुटिलम् अनच्कम् अनुच्चारेण अनच्कम् अकारम् आरभ्य अहकार पर्यन्तं स्वराणाम् उच्चारणं तत्र यन्न भवति और भङ्ग्या यदि तत्र स्वराणां विना व्यञ्जनानाम् उच्चारणं न शक्यते। अतएव केवलं समस्त वर्णवर्ज्यं नादात्मना या कुण्डलिनी शक्ति तत्र रवः यद्भवति स्वपरयोः तो एवं उच्चार प्रयत्न निरपेक्षतया स्वपरयोः स्वकीये परेषां स्वारसिके एव उच्चारे अवधाय निखिलम् अपि जगद्वेदयेत्। अर्थात् संसारे यः कश्चिदपि स्यात् तस्य वेददीक्षां सम्पादयितुं शक्नोति समर्थः भवति। एवं विधः गुरु असौ तत्तत् स्थानगत्या भ्रमं दधानः शाक्तो वेद उक्तः। अतएव अस्य तत्तत् स्थान संबंधी ये द्वादशान्तावस्थे शिवात्मनि शक्तिमति उच्चैः चरण सामरस्य आसाद्य या प्रत्यशक्तिः सौरं चान्द्रम् इत्यादि आड़ीं विधाय या पिंगलां विधाय पूर्णाया अभ्यन्तरे या तस्मिन् यत् शिवात्मनि शक्तिमति उपरि द्वादशान्त पर्यन्तं यत् तस्य संचारस्य सामर्थ्यं यत् प्राप्यते तेन
अत्र कौलमते कुण्डलिन्या स्थानं जन्माधारे यद्वा स्वाधिष्ठाने भवति तत्र सततोदितं शृङ्गाटकासनस्थं प्राणशक्तिभेदितया या भगवती उक्तप्रकाराः ताम् एव यः उच्चारे स्वपरयोः स्वकीये वा साध्ये शिष्ये वा यः तस्य उत्थापने समर्थः भवति सः सम्पूर्णं जगतीं जगत्याः वेदने समर्थः जायते। असौ तत्तत् स्थानगत्या भ्रमं दधानः शाक्तो वेद इत्युच्यते। तो तत्तत् स्थानेषु यद् भ्रमणं भवति तस्य शाक्तवेद इति नाम। चतुर्थः प्रथमः भवति मन्त्रवेदः, द्वितीयः नादवेदः, तृतीयः बिन्दुवेदः, चतुर्थः शक्तिवेदः। अथ एतदनुशक्तं भुजङ्गवेदम् अभिधातुम् आह। तदनन्तरं भुजङ्गवेदः पंचमः। सा चैव परमा शक्तिरानन्द प्रविकासिनी जन्मस्थानात् परं याति फणपञ्चकभूषिता। सा एव परमा शक्तिः यया आनन्दं विकसति सा एव जन्मस्थानात् अर्थात मूलाधारात् यद्वा आधारमंडलात् अथवा विशुद्धिचक्रात् जन्मस्थानात् परं याति फणपञ्चकभूषिता। सा शक्ति कुंडलिनी पंचफणान्विता इति पंचफण इति पंच प्राणानां पर्यायः निदानं परमति द्वादशावस्थितं परं याति द्वादशान्त पर्यन्तं गच्छति शक्तिमन्तं शिवं प्राप्नोति। एवं पंचफणा देवी निर्गताधारमण्डलातित्युपक्रम्य गता सा परमाकाशं परं निर्वाणमण्डलम् फणपञ्चकभूषितत्वम् एव प्रपञ्चयति। इदानीं पंचफणाः पंचफणानां किं रहस्यम् इति अग्रे वक्ष्यति। कलास्तत्त्वानि नन्दाद्या व्योमानि च कुलानि च ब्रह्मादि कारणान्यक्षाण्येव सा पंचकात्मिका। अत्र पंच प्राणात्मिका तो साधारण अर्थः। अत्र विशिष्टे अर्थे पंचकलाः तत्त्वकलाः नन्दाद्याः नन्दा किमन्ति नन्दा पूर्णा जया रिक्ता भद्रा इति पंचतिथयः सन्ति। जी नन्दा जया रिक्ता पूर्णा इति पंचतिथयः कलाः निवृत्ति प्रतिष्ठा विद्या शांति शांत्यातीता। पंचकला पंचतत्वानि पृथिव्यप्तेजवायुराकाशाः कलास्तत्वानि व्योमानि च पंचव्योमाः भवन्ति। पंच आकाशव्योमानि सन्ति। तत्र जन्म नाभि हृदय बिन्दुस्थानानि इति व्योमानि इति प्रोक्तं। पंचव्योम इति स्थाने पंचव्योमाः भवति। स्थूलाकाशः सूक्ष्माकाशः चित्ताकाशः चिदाकाशः एवं पंचव्योमानि सन्ति। कुलानि महाकौल कौलाकुल कुलाकुलाख्यानि। पंचकुलानि महाकौल कौल अकुल कुलाकुल महाकौल कौल अकुल कुलाकुल कुल अकुल एवं पंचविधाः पंचकुलानि सन्ति पंचव्योमानि सन्ति पंचतिथयः सन्ति पंचकलाः सन्ति पंचतत्त्वानि सन्ति। ब्रह्मादिकारणानि विष्णु रुद्र ईश्वर सदाशिवः यद्वा ब्रह्मस्थाने इति जन्मस्थाने इत्यस्य पर्यायः द्वादशान्त एव कृतः। एवं पंचप्रकारा सा ब्रह्मादि कार्याणि अक्षाणि एव अक्षाणि श्रोत्रचक्षुरसना जिह्वा घ्राण इत्यादि पंचकरणानि सा पंचकात्मिका। ये पंचफणाकृतयः भुजंगमाकृतिः या प्रोक्ता सा एवं तस्याः निदानम् ईदृशं वर्तते। एवं पंचप्रकारा सा ब्रह्मस्थान विनिर्गता ब्रह्मस्थाने विशन्ति तु
तडिल्लीना विराजति। एक ब्रह्मस्थान विनिर्गता ब्रह्मस्थान जन्माधारात् ब्रह्मस्थान द्वादशान्तम्। अत्र द्विविध ब्रह्मस्थानं भवति। एकः ब्रह्मस्थानं क्व भवति? मूलाधारे कन्दः यद्वा स्वादिष्ठानचक्रम्। कौलुमते वाममार्गे कुण्डलिन्याः स्थितिः स्वाधिष्ठाने भवति। अतएव ब्रह्मस्थान इति जननस्थानं यत् प्रोक्तं जन्माधारः तस्य स्वाधिष्ठानचक्रम् अपि अर्थः सुसंगतम्। एवं पंचप्रकाराः ब्रह्मस्थानात्। हाँ जी, श्रीचरणः स्वाधिष्ठानचक्रादेव वृद्धिर्भवति न? स्वाधिष्ठानचक्रादेव मूलाधार तत्र क्रियायां भवति, किन्तु ऊर्ध्वगतिः स्वाधिष्ठानचक्रादेव प्रारभ्यते वा? ऊर्ध्वगति स्वाधिष्ठानात् एवं भवति। यतोहि अत्र द्विधा प्रक्रिया समयाचारे भवति। समयाचारे ये नैष्ठिका ऊर्ध्वरेतसः ते कुण्डलिन्याः उत्थापन समये मूलाधारात् उत्थाप्य और स्वाधिष्ठानस्य यंग रंग लंग बंग बम भम मम यम रंग लंग इति षड् दलानि भित्वा तदनन्तरं सार्धत्रिः प्रदक्षिणं कृत्वा स्वाधिष्ठानस्य वेधः न क्रियते। वेधः न क्रियते नैष्ठिके समयाचारे स्वाधिष्ठानचक्रस्य वेधः न क्रियते और सार्धत्रिवारं परिक्रमां कृत्वा आगम्यते मणिपुरचक्रे आगम्यते। कुलाचारे कुंडलिनी स्वाधिष्ठान पर्यन्तम् एव उत्थाप्यते। तत्र तस्य वेधः भवति यत् पंचमेन मकारेण यद्वा ये अपरा किमासीत् यद्द्वितीय तत्र अस्माभिः किमधीतं तृतीयेन आद्यं मध्यं द्वितीयं मीनं मुद्रा तृतीयेन यदि तृतीयं गुरोः गुरुक्रमानुसारेण तृतीयस्य और अन्य मपंचक पक्षे पंचमेन तस्य वेधः क्रियते स्वाधिष्ठानस्य। तदनन्तरं भवति कुण्डलिन्याः ऊर्ध्वस्थितिः ऊर्ध्वगमनम्। अत्र यतोहि वेददीक्षायाः प्रकरणं भवति, अतएव गुरुणा अपि ये सर्वं गुरूणां कृते प्रोक्तं। गुरुणा कथं शिष्यस्य तत् संयोज्य नादादिकं संयोज्य गुरुदीक्षा वेददीक्षा कथं करणीयम् इति भवति शिष्याणां कृते। अत्र ब्रह्मस्थाने विशन्ति तो ब्रह्मस्थाने विनिर्गता स्वादिष्ठान मूलाधान इत्यादि यस्य यादृश क्रमः स्यात् ततः निर्गतः ब्रह्मस्थाने विशन्ति तो तडिल्लीना विराजते। तडिल्लेखावत् तत्र अतीव सूक्ष्माः यत्र प्रोक्तं तंत्रशास्त्रेषु तादृशीं ब्रह्मस्थाने चतुर्द्वादशान्ते विशन्तीं सा विराजते। प्रविष्टा वेधयेत् कायम् आत्मानं प्रति वेधयेत्। तो ताम ब्रह्मस्थाने विशन्तीं यदानीं ब्रह्मस्थाने प्रविष्टाः तदानीं वेधयेत् कायम् आत्मानं प्रति भेदयेत्। एवं भुजंगवेधस्तु कथितो भैरवागमे। यदानीं द्वादशान्ते लीना भवति तदानीं शरीरस्य वेधः क्रियते और आत्मनः अपि वेधः क्रियते। आत्मानं प्रति भेदयेत्। एवं भुजंगवेधस्तु अस्य भुजंगवेध इति नाम। कायम् इति चक्राधारादि रूपम्। एतेषां मते नवचक्राणि भवन्ति, केषाञ्चित् मते 12-13 पर्यन्तं भवति। तो कायं चक्राधारादि रूपं शरीरं वेधयेत्। ननु कायवेदेन आत्मनः किं स्यात् इत्युक्तम् आत्मानं प्रति भेदयेत्। भुजंग कुटिलाकारा अधो नाभिर्व्यवस्थिता। नाभिरधः अर्थात और मूलात् उपरि प्रबुद्धा फणिवत् गच्छेत्। फणा पंचक भूषिता पंच फणान्विता सा और यथा भुजंगः उपरि गच्छति एवं भुजंगवत् उपरि गच्छेत्। पंचकात् पंचकं यावत् पंचकात् यावत् भुजंग यावत् वेदं भुजंग संगितम्।
पंचकात् पंचकम यद पंचकम आदौ प्रोक्तम कला तत्व नंद तिथिः व्योम कुल एवं पंच भवति पंचकात् पंचकम यावद वेद भुजंग यावद वेदम भुजंग संयुक्तम तदनन्तरम आत्मना विभेद्य आत्मनः प्रतिभेदयेत् आत्मानं प्रतिभेदयेत् एवं भुजंग वेदस्तु कथितो भैरवागमे। ये भुजंग वेदः स्पष्टं जातम्। तावद् भावयते चित्तं यावत् चित्तं क्षयं गतः क्षयं गतं क्षीणे चित्ते परेशानी परानंद उदाहरतः। तावत् चित्तं भावयेत क्षीणे तावद् भावयेत यावत् चित्तं क्षयं गतं। चित्तस्य क्षयः विकल्परूप परित्यागः। अत्र प्रकारान्तरे चित्तं यथा अस्माभिः किम् अधीतम् अत्र षट्त्रिंशत् तत्त्व संदोहकारेण तु प्रकृतिरेव चित्तम् इति प्रोक्तम्। अन्यथा तो यद् मनोबुद्धि अहंकार ये अंतःकरण तृतीयम् एव तावद् भवन्ति, किन्तु अत्र चित्तं प्रकृति पर्यायः चित्तम् इति उक्त्वा चित्तं वेधयेत्। तो चित्तस्य संकल्प विकल्पात्मकत्वं चिंतन कर्तृत्वं विकल्पादि अधिष्ठानत्वं यदि यावत् सामान्यं सर्वत्र तावद् भावयते चित्तं यावत् चित्तं क्षयं गतम्। अतः चित्तं नाम चिंतन व्यतिरिक्तम् अन्यत् किमपि नास्ति। यावत् विकल्पानां क्षयः भवति विकल्प रूपता परित्यागः यदानीं भवति तदानीं चित्तक्षयः भवति। अर्थात् चित्तं नाम पृथक् किमपि नावशिष्यते, प्रकृति मात्रम् अवशिष्यते। क्षीणे चित्ते सुरेशानि परानंद उदाहरतः। प्रत्यभिज्ञायां किं भवति? अत्र कोऽपि सतीशाजी सन्ति तेषां कश्चित् शिष्यः वा वर्तते? न सन्ति। अच्छा। चिति संकोचात्मा चित्तम चितिरेव चैतन्य पदात् अवरूढ़ा चिति संकोचात्मा चित्तम भवति। तो यदानीं चित्तं संकुचिता चितिरेव चित्तं भवति। यदानीं चित्तं संकुचितावस्थां परित्यजति अर्थात विकल्प रूपतां परित्यजति तदानीं परानंद एव तावत् आविर्भवति। निर्विकल्प चमत्कारात्मा परानंदः उदाहरतः अर्थात परानंदात्मना अवस्थानं भवति। अतएव अस्य सर्वतो भेद विगलनम् इत्याह। शाक्तवेदः तदनन्तरम् आसीत् भुजंग वेदः जातः। परात्मिका परावेदः मंत्रवेदः नादवेदः बिंदुवेदः शक्तिवेदः भुजंगमवेदः और परात्मिका वेदः। षड्विधा वेदः भवति षट्। तो एवं षोडा वेदः एषाम् अतएव अस्य सर्वतो भेद विगलनं मिथ्या। अस्य शिशोः सर्वथा भेदस्य विगलनं भवति। द्वैतभावः संपूर्णं लीनं भवति। नेन्द्रियाणि न वै प्राणानान्तःकरणगोचरः न मनो नापि मंतव्यं न मंता न मनिक्रिया सर्वभावपरिक्षीणः परवेद उदाहरतः। अस्य परवेद इत्यस्य शाम्भववेद अपि पर्यायः। तत्र यथा ये गायनं क्रियते मनोबुद्ध्यहंकार चित्तानि नाहं भवति न वा? अत्र प्रत्यक्षम् अनुभूयते। इंद्रियाणि न वै प्राणा नान्तःकरणगोचराः। न तु इंद्रियाणि न तु प्राणाः अन्तःकरणगोचराः। अन्तःकरणानां विषयः मनः मंतव्यं न मंता न मनिक्रिया। मननस्य मंतव्यम और मंता मननकर्ता मनिक्रियाः मननक्रियायाः सर्वभावः सर्वं तत्र क्षीयते। वह परवेदानन्तरं सर्वभावपरिक्षीणः परवेद उदाहरितः। प्रकारान्तरेणापि अस्य बौधात्वं दर्शयति। तो
ये परवेदः अपि बहुप्रकाराः वर्तते। परवेदः मनुशक्तिभुवनरूपज्ञापिण्डस्थाननाडी परभेदात् नवधा कलयन्त्यन्ये वेदं गुरवो रहस्यविदः। अस्य नाम परवेदस्य ज्ञानवेदः, पिण्डवेदः, स्थानवेदः, नाडीवेदः, परवेदः इत्यादिवत् रहस्यविदः गुरवः एवं नवप्रकारं वेदम् इति ज्ञापयन्ति। एतदेव क्रमेण लक्षयति। मनुशक्ति भुवन रूप, मनुवेद शक्ति रूप, भुवन रूप, भुवन रूप ज्ञा पिंड रूप पिंड स्थान नाड़ी एवं नवधा अस्य पर्यायाः प्रकाराः सन्ति परवेदस्य। श्रीशर्मः अत्र मनुवेदः इति मन्त्रवेदः भवति वा? मन्त्रवेदः एव। अस्य प्रकारान्तरेणापि अस्य वेदस्य यद्वात्र वेदजात संपूर्णस्य वेदस्यैव वेददीक्षायाः नवप्रकाराः, आदौ पञ्चप्रकाराः प्रोक्ताः, इदानीं नवप्रकाराः अपि सन्ति। ये परवेदस्य नहीं, परवेदः अस्य वेदस्य सर्वभावपरीक्षिणः परवेदः उदाहरतः, तो मन्ये परवेदस्य एव पर्यायाः सन्ति। सो श्रीचरण यदि संगति परमे व्योमन् इति संगति वर्तते वा? परमे व्योमन् ऋचोक्षरे परमे व्योमन् इति अत्र संगति वर्तते वा? परमे व्योमन् परव्योमः अत्र पञ्चव्योमेषु पञ्चव्योम इति यत् प्रोक्तं पञ्चव्योमाः अस्य पंचकात्मिका फणपञ्चक इति रस्ये तेषु व्योमानि अपि उदाहृतानि सन्ति, किन्तु एतेषां त्रिकशास्त्रे पञ्चव्योम इति स्थाने जन्म नाम स्वाधिष्ठानं, नाभिः मणिपुरं, हृदये अनाहतं बिन्दुः, आज्ञाचक्रे यद्वा तत्र विशुद्धि इत्यस्य पृथक् वर्णनं नास्ति। अत्र व्योमानि इति तत्तत् स्थानानि भवन्ति। अस्माकं तन्त्रे तु ये व्योम पञ्चव्योमाम्बा भवति, हकार सकार क्षकार खकार फकार रकारः। तो ऐं बीजस्य वाग्भव बीजे बीजस्य आदौ हकार सकार फकार खकार फकार और रकार पंचानां योजने पंचव्योमाम्बा पंचव्योमानां अस्य नाम एव आगमेषु पंचव्योमाम्बा इति लिखितं। पंचव्योमानि पंच फणाकारस्य भुजंगस्य भुजंगवेद प्रसंगे पंचफणाकारः भुजंगः किं भवति तत्र पंचकेषु यत् व्योमपञ्चकं यत् प्रोक्तं तद् भवति व्योमपञ्चकं। तत्र मन्ये ऋचोक्षरे परमे व्योम इत्यस्य एभ्यः परमे व्योम परमव्योम अनेन परमाकाशः एभ्यः न स्वीकृतम् तन्त्रागमे। अस्माकं श्रीविद्याक्रम एव पञ्चव्योमाम्बा, तत्र परमाकाशः भवति। ऋचो अक्षरे परमे व्योमन् इति मन्त्रे यः परमाकाशः उल्लिखितम् अस्ति तत् केवलम् अस्माकं क्रमे। अत्र तु नाभिः, तत्र तु आधार स्वाधिष्ठान, नाभि जन्म, नाभि हृत कुंडली हृत बिंदु स्थानानि सन्ति पंचव्योमपदेन। तो प्रकारान्तरेण अपि अस्य बहुधात्वं दर्शयति। तो अस्य अत्र वेद इति अनेन संगतिः स्यात्। वेदस्य एतावता पंच प्रकाराः वेदाः
वर्णिताः नव प्रकार मनुवेद शक्तिवेद भुवनवेद रूपवेद ज्ञानवेद पिंडवेद स्थानवेद नाड़ीवेद नाड़ी परवेदः तो नाड़ी परभेदा नवधा कलयन्त्यन्ये अन्ये एतत् संप्रदाय अन्ये एतेषां मते तु पंच एव सन्ति किन्तु अन्ये वेदम् अत्र वेदं गुरवो रहस्य विदः अन्ये वेदम् इति दकार इति स्थाने धकारः पाठभेदः अत्र सुसंगतं वेदम् इत्यस्य कश्चित् संगतिः न प्रतीयते भेदः वा इदानीम् एतेषां वर्णनं भवति परवेद वेद एव परभेदात् मनुवेदः शक्तिभेदः भुवनवेदः रूपवेदः रूपज्ञवेद पिंडवेदः स्थानभेदः नाड़ीभेदः परभेदः नाड़ी पर इति पृथक् वर्तते पर इति एवं आहत्य नव प्रकाराः वेदाः सन्ति नवधा कलयन्त्यन्ये वेदम् इति स्थाने वेदं दकारस्य धकारः क्रियताम् वेदं गुरवो रहस्य विदः एतदेव क्रमेण लक्ष्यन्ति इदानीं मनुवेदः पुरा यत् प्रोक्तं ज्वालाकुलं भावयित्वा तत्र मण्डलादिकं विचिन्त्य अष्टदलं प्रकृत्य तन्मध्ये जीवं विभाव्य ज्वाला सदृशं ज्वाज्वल्यमानं जीवं विभाव्य तस्य वेदः यत् प्रोक्तं तत् मनुवेदः अत्र तु भिन्नः क्रमः माया गर्भाग्निवर्णौघ युक्ते त्र्यश्रेणीमण्डले त्रिकोणमण्डले माया अग्निवर्णाः रेफाः और ऊर्ध्वमुखे त्र्यश्रेणी त्रिकोणे माया बीजं ह्रींकारं लिखित्वा ध्यात्वा ज्वालाकरालेन माया युक्ते त्रिश्रेणीमण्डले ध्यात्वा ज्वालाकरालेन तेन ग्रन्थीन् विभेदयेत् तत्र ज्वालाकराल अतीव ज्वाज्वल्यमानं वह्निशिखां भावयेत् तेन ग्रन्थीन् विभेदयेत् पुष्पैर्हन्यात् योजयेत् च परे मंत्रा विधो विधिः पुष्पैर् तस्य हननं क्रियते ताडनं क्रियते योजनं क्रियते परे परतत्वे योजनं ग्रन्थीन् विभेदयेत् नाम ग्रन्थि आधारम् आरभ्य द्वादशान्तपर्यन्तं सर्वासां ग्रन्थीनां भेदनं कृत्वा पुष्पेण ताडनादिकं कृत्वा तेषु योजनं परे तत्वे योजनं कृत्वा तस्य मन्त्राविधो विधिः तत्र भवति मन्त्रवेदः स्पष्टम् ललिता सहस्रनामपि वर्तते न ज्वालामालिकाक्षिप्त वह्नि पुराकार शोभनं वह्नि पुराकार मध्ये गायति तो तद्वत् ज्वालाकरालेन माया त्रिकोणम् अग्निबीजं त्रिकोणं भवति त्रिकोणम् अभ्यन्तरे ह्रील्लेखां लिखित्वा और तत्र त्रिश्रे मंडले ज्वालाकरालेन शिष्यम् उपावेश्य यद्वा शिष्यस्य हृदये एवं ध्यात्वा कंदमारभ्य द्वादशान्तपर्यन्तं यत् पुरा प्रोक्तं ब्रह्मस्थानात् विनिर्गता ब्रह्मस्थाने विषेत् ब्रह्मस्थाने किमासीत् विनिर्गता ब्रह्मस्थाने विशन्ति तु तद्वत् परतत्वे योजनेन पुष्पैर्हन्यात् पुष्पैः हननम् अत्र स्पष्टं नास्ति अस्माकं क्रमे पुष्पैः पुष्पहननेन नामकरणं क्रियते परे मंत्राविधो विधिः एवं मंत्रवेदः भवति पुरा यत् प्रोक्तं तस्मात् किञ्चित् भिन्नं वर्तते तन्त्रान्तरे भिन्न भिन्न क्रमः नाड्या विष्या नाड्या आविश्य अन्यतरया चैतन्यं कंदधामनि अन्यतरा नाड़ी इडा पिंगलां विहाय और सुषुम्ना वर्तमना शिष्यं प्रविश्य कंदधामनि पिंडीकृत्य परिभ्रम्य पंचाष्टशिखया हठात् ये पंचाष्टशिखा किं भवति पंचाष्ट चत्वारिंशत् वा चत्वारिंशत् पंचाष्ट चत्वारिंशत्
अनेन किं लिखितं? पञ्चाशीति। चत्वारिंशदपि तत्र व्याख्यानं वर्तते अत्र द्वादशान्त पंचाष्टक इति पंच कर्मेन्द्रियाणि अष्टौ बुद्धिन्ते पंचाष्टक इत्यस्य अर्थः पंचकर्मेन्द्रियाणि अष्टौ अंतःकरण अंत बुद्धिन्द्रिय पंचकम अंतःकरण त्रयम् पंच शब्द स्पर्श श्रोतृत्व चक्षुरसना जिह्वा ग्रहण और मन बुद्धि अहंकार पंचाश्च शिखया हठात् पिंडीकृत्य परिभ्रम्य कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि अंतःकरण त्रयम् अनेन पंचाष्ट शिखया हठात् शक्तिशूलाग्रगमितं क्वापि चक्रे नियोजयति। शक्तिशूलाग्रगते शक्तिशूलस्य अग्रे तं नीत्वा और क्वापि कस्मिंश्चित् अपि चक्रे नियोजयति, चक्रेण नियोजयति। शक्त्या इति शाक्तो वेदोऽयं सद्यः प्रत्ययकारकः। अनेन सद्यः प्रत्ययः भवति। शक्तिशूलाग्रगमितं क्वापि चक्रे नियोजयेत्। पिंड अस्य विधिः सर्वादो गुरुः नाडीमाविश्य चैतन्य कंदधामनि तस्य चैतन्यं पिंडीकृत्य परिभ्रम्य और पंच ज्ञानेन्द्रिय पंच कर्मेन्द्रियाणि त्रि अर्थात त्रयोदशान् पिंडीकृत्य परिभ्रम्य शक्तिशूलाग्रे नियोज्य और क्वाप चक्रे नियोजयेत् शक्त्या चक्रे नियोजयेत् इति शाक्तवेदः सत्य प्रत्यय कारक। अनेन शाक्तवेदेन शिष्यः अनेन सद्यः प्रत्ययः भवति। प्रत्ययः नाम शिष्यः विद्धः नवा वेददीक्षा जाता वृत्ता नवा इति अनेन लक्षणे तस्य विद्धस्य लक्षणानि स्पष्टतया प्रतीयन्ते। आधारात् निर्गतया शिखया ज्योत्स्नावदातया रभसात् अंगुष्टमी मूलपीठक्रमेण शिष्यस्य दीनया व्योमनि देहं स्वच्छीकृत्य क्षादीनान्तान् स्मरेत पुरोक्त पुर्योगान् निजमण्डल निर्ध्यानात् प्रतिबिम्बयति भुवनवेदः। चतुर्था भुवनवेदः अत्र पादांगुष्टं भवति दक्षपादांगुष्टं तत्र कालाग्निरुद्रस्य स्थानं भवति। ततः मूलपीठ मूलाधारादिक्रमेण शिष्यस्य लीनया व्योमनि शिष्यस्य व्योमनि लीनया अर्थात व्योमनि लयादिकं कुर्वाणः कुर्वन् देहं स्वच्छीकृत्य निर्मलीकृत्य क्षादीनान्तान् क्षकारम् आरभ्य अत्र नान्तान् स्मरेत् पुरोक्त पुर्योधान्। अत्र क्षादीनान्तान् इत्यस्य संगति न भवति तो फादीनान्तान् इति सुसंगतम्। फादीनान्तं विपरीतक्रमेण यद्वा क्षादीनान्तान् अंगुष्ठमूलक क्षादि तत्र क्षकारम् आरभ्य नकार पर्यन्तं क्षकारम् आरभ्य क्षादि एव क्षादीनान्तं क्षादीनान्तान् स्मरन् पुरोक्त पुर्योगान् भुव उपरि यत् भुवनानि सन्ति तान् स्मरन् निजमण्डल निर्ध्यानात् निजमण्डलस्य ध्यानादिकं कुरु आत्ममण्डलस्य वा निर्ध्यानात् प्रतिबिम्बयते भुवनवेदः। एवं भुवनवेदः भवति। भुवनवेदपर्यन्तम् अस्माभिः अग्रे श्वः रूपवेदः भविष्यति। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे। ये वेद दीक्षायाः प्रकाराः कति सन्ति येषां मते त्रिकश मते कति सन्ति मन्य तन्त्रान्तरेषु कति सन्ति इति अवश्यमेव ज्ञातव्यम्।
श्रीचरणः तत्र जयद्रथ महाभागः त्रयोदशसङ्ख्याकः इति पञ्च पंचाष्टशिखया पञ्चाशीत्या पंचाष्टशिखा तत्र पंचशिखा कर्मेन्द्रियाणि पंच ज्ञानेन्द्रियाणि और अंतःकरण तृतीयम् आहत्य अष्ट संख्या भवति। एतान् पिण्डीकृत्य और शक्ति शूले नियो शक्ति शूलम भवति। ये नाभि कमलात् एकं त्रिशूलम् इव भवति। नाभि कमलात् त्रिशूलं भवति। परा अपरा परा चित्परा इति त्रिशूलं भवति। तस्य दण्डः भवति कालकर्षिणी कालसंकर्षिणी। तस्य नाम शक्ति त्रिशूलं वा शक्तिशूलाग्रगमितं क्वापि चक्रे नियोजयेत्। तत्र कस्मिंश्चित् चक्रे तं मूलाधारात् उत्थाप्य तत्र शिष्य पुर्यष्टकं तत्र नियोजयेत्। शक्त्या इति शाक्तो वेदोऽयं सत्यप्रत्ययकारकः। शिष्यः तत्क्षणात् कृतकृत्यः भवति। अनेन तस्य प्रत्ययः भवति गुरोः यत् शिष्यस्य वेददीक्षा संजाता इति प्रत्ययः भवति। ओम उद्दाम काम परमार्थ सरयूज षण्ड चंड द्युति द्युतिमुपासित षट प्रकाराम मोहद्वीपेन्द्र कदनोद्यत बोध सिंह लीला गुहां भगवतीं त्रिपुरां नमामि। गणेश बटुकस्तुता रति सहाय कामान्विता स्मरारिवरविष्टरा कुसुम बाण बाणैर्युता अनंग कुसुमादिभिः परिवृता च सिद्धैस्त्रिभिः कदम्बवनमध्यगाओ त्रिपुर सुंदरी पातु नः। अद्य नित्या षोडश कारणवस्य किं भवति? कामबीजस्य ध्यानेन योषिदाकर्षणादिकं यः प्रोक्तं कामकूटस्य ध्यानेन। ये भवतां पाठे दिवाकर महाभागा जी वाञ्छा जी स्वामी जी। कल्पतायाः जी ग्लौं गम इत्यस्य अनन्तरं जी यत् भवति ग्लौं गम। अच्छा गणपतये इत्यस्य पूर्वं किमस्ति? श्रीं ह्रीं क्लीं ग्लौं गम श्रीं ह्रीं क्लीं पूर्वं विद्याबीजं। हाँ तदनन्तरम् असकहलहरिं नहीं सकल का ये इत्यादिकं कई इत्यादि वाग्बीजं। वाग्कूटं वाग्भवकूटं तदनन्तरं गणपते मध्यमकूटं तदनन्तरं वरवरद शक्तिकूटं तदनन्तरं सर्वजनं मे वशमानय स्वाहा। तो यत्रापि एतेषाम् अस्य श्रीविद्यायास्तु साधर्म्यं साधयेत् साधितो मनुः अस्य फलं वर्तते। यस्य मंत्रस्य साधनेन श्रीविद्या मंत्रस्य पंचाक्षरी मंत्रस्य एव अपि साधर्म्यम् अस्य अनुरूपम् एव अस्य सिद्धिर्भवति। जी श्रीविद्या अत्र वाञ्छायां दीक्षिताः दीक्षितापि श्रीविद्यायां दीक्षिता एव मन्यन्ते। जी तद् ह्यः अस्माभिः किम् अधीतम् आसीत्? कः श्लोकः? मुद्रापद निवर्चनम्। श्लोकः कः? प्रथमश्लोकः श्लोकादारभ्य तृतीयविश्रामः तृतीयविश्रामे प्रथमश्लोकः। तृतीयविश्रामे प्रथमः श्लोकः। पठ्यताम्। श्रीदेव्युवाच पटलं तृतीयः पटलः। तृतीयपटलः तृतीयविश्रामः तृतीय पृष्ठ संख्या ज्ञायते?
मदीये पुस्तके 243 पृष्ठे परञ्च अस्यां हिंदी टीका अपि वर्तते। अच्छा, बहु पुस्तके भवतां पुस्तके पृष्ठसंख्या किम्? 40-शतम्। अच्छा, 40 शतम् 140 द्वितीयपटलस्य तृतीयपटलस्य वा? तत् प्रारम्भः। तृतीयपटलः देव्योवाच त्वयैव भगवन् त्रिपुरामुद्रा त्रिपुरामुद्रा भगवन् त्रिपुरामुद्राः सूचिताः प्रकाशिताः कथं विश्वविरचनं तासां क्रियते वद शङ्कर। ईश्वर उवाच शो देवी प्रवक्ष्यामि मुद्रा सर्वार्थसिद्धिदाः याभिर्विरचिता विस्तु सम्मुखात् त्रिपुरा भवेत्। ईश्वर उवाच तत्र सेतुबन्ध कस्यचित् पार्श्वे नास्ति, मया सेतुबन्ध प्राप्तं तमेव भवतां किं सेतुबन्ध वर्तते? एवं अनल्पप्रयोगशरीरं द्वितीयं पटलं व्याख्येय इदानीम् 28सूत्रसन्दर्भस्य देवतासान्निध्यकरमुद्रा विन्यासप्रतिपादकस्य तृतीयस्य पटलस्य व्याख्या लिख्यते। देव्युवाच इत्यादि। मुद्रा काश्चन शक्तयः। मुद्रा इति पदं परिभाष्यते मोचयन्ति ग्रहादिभ्यः पाशौघं द्रावयन्ति च मोचनं द्रावणं यस्मात् मुद्रास्ता शक्तयो मताः। मुद्रा शक्तिः द्रावणात् पाशजालस्य तत्परस्य च मोचनात् मुद्रापीठमिति प्रोक्तं कामरूपं नमामः। त्रिखण्डा मुद्रा सर्वादो महात्रिपुरसुन्दरी इत्यस्य परिवृत्य करौ स्पृष्ट्वा अंगुष्टौ कारयेत् समौ अनामान्तरकृते कृत्वा तर्जन्यौ कुटिलाकृति कनिष्ठिके नियुञ्जीत निजस्थाने महेश्वरी त्रिखण्डैषा महामुद्रा त्रिपुरा वाहन कर्मणि। तो ये अस्य कथं निर्मीयते इति यावत् प्रोक्तम्। योनि मुद्रा ज्ञायते सर्वेभ्यः? जी। तो योनि मुद्रां निबध्य अवलोक्य ये योनि मुद्रा जाता जी जाता। तदनन्तरं ये कनिष्ठिका प्रसार्यते, कनिष्ठिका मध्यमा प्रसार्यते, अभ्यन्तरे क्रियते और अंगुष्टं नियुज्यते। मध्यमा अभ्यन्तरे क्रियते। ये त्रिखण्डा मुद्रा त्रिपुरा वाहन कर्मणि ये त्रिखण्डा मुद्रा भवति। योनि मुद्रां निर्मीयताम्, योनि मुद्रां निर्माय कनिष्ठिका बहिः कृत्वा नियुज्यताम्। तदनन्तरं अग्रम नियुज्य और अनामिकां तर्जन्या निपीड्य पुष्टाग्रम संयोज्य मुद्रा त्रिखण्डा मुद्रा। जी। त्रिखण्ड अनया त्रिपुरायाः आवाहनं क्रियते। अत्र यद् लिखितं तच्च कंठस्थं करणीयम्। परिवृत्य करौ स्पृष्ट्वा अंगुष्टौ कारयेत् समौ अनामान्तरे कृत्वा तर्जन्यौ कुटिलाकृतिः कनिष्ठे नियुञ्जीत निजस्थाने महेश्वरी त्रिखण्डैषा महामुद्रा त्रिपुरा आवाहन कर्मणि। इदानीं देव्याः आवरणानाम् एकैकायाः आवरणस्य मुद्रा भवति। मध्यमे मध्यगं कृत्वा कनिष्ठाङ्गुष्ठरूपिते तर्जन्यो दण्डवत् कृत्वा मध्यमो पर्यनामिके एषा तु प्रथमा मुद्रा सर्वसंक्षोभकारिणी। मध्यमे मध्यगे कृत्वा कनिष्ठाङ्गुष्ठरूपिते मध्यमा कृता कनिष्ठाङ्गुष्ठरूपिते मध्यमा कनिष्ठा अंगुष्ठयोः आरोप्य मध्यमा मध्यमे कृत्वा कनिष्ठाङ्गुष्ठरूपिते रोधिते वा
कनिष्ठ ये अस्मिन् बहु पाठभेदः वर्तते, क्वचित् रूपिते क्वचित् गोपिते एवं मध्यमे मध्यगे कृत्वा इत्यारभ्य संक्षोभणिकारिणी इत्यन्ता व्याख्या लिख्यते। मध्यमाङ्गुलिद्वयं मध्यगं कृत्वा मध्यस्थितं क्रियते, मध्यमाद्वयं मध्यमयोः पर्वनामिके इति मध्यमायाः मध्यमा मध्यमे कृत्वा मध्यमे पर्यनामिके एवं सर्वसंक्षोभणी सर्वसंक्षोभणी प्रथमा कनिष्ठांगुष्ठरूपिते अनामिके क्रियेते परमेशानी सर्वविद्राविणी स्मृता सर्वसंक्षोभिणी। और यदानीं एक सर्वसंक्षोभिणी और यदानीं मध्यमा तर्जनी सरला क्रियते तदानीं सर्वविद्राविणी। यदानीं कुटिलाकृति क्रियते एवं तो ये भवति सर्वाकर्षिणी सर्वाकर्षिणी। अंगुष्ठाकार रूपाभ्यां मध्यगे त्रिपुरे भवतां जो यदानीं कदाचित् सन्निहिताः भवन्तः सन्निहिताः सन्तु तदानीं ज्ञापयिष्यामि। मध्यमा तर्जनीभ्यां तु कनिष्ठानामिके समे अंकुशाकार रूपाभ्यां मध्यगे परमेश्वरी एवं भवति। इयमाकर्षणी मुद्रा त्रैलोक्याकर्षणक्षमा त्रैलोक्याकर्षणकारिणी लोकाकर्षणकारिणी। पुटाकारौ करौ कृत्वा तर्जन्यावंकुशाकृति परिवृत्य क्रमेणैव मध्यमे तदधोगते क्रमेण तेन देवेशि कनिष्ठानामिके अपि संयुज्य निनिविडास्तव अंगुष्ठा वक्रदेशता मुद्रेयं परमेशानी सर्वावेशकरी करौ संपुटाकार एवं तर्जन्यांकुशाकृतिः परिवृत्य क्रमेणैव मध्यमे तदधोगते मध्यमा अनामिका इत्यस्य अंतराले और ये अस्य अंतराले कृत्वा मध्यमे तदधोगते क्रमेण देवी कनिष्ठिका अनामिके अपि एवं कृत्वा ये मुद्रा भवति सर्वावेशकारिणी। अस्माकं मते सर्ववश्यकारिणी सर्वावेशकरी स्मृता सर्ववशंकरी मुद्रा यद्वा सर्वावेशकरी मुद्रा यथा स्यात् तथा हस्तयोः पुटकाकारकरणं पराङ्मुखेन इति सम्प्रदायः। एवं केचन एवं कुर्वन्ति एवम् इच्छन्ति। अस्माकं तु एवमेव निर्मीयते। सम्मुखौदुकरौ कृत्वा मध्यमा अंगुली सम्मुखौदुकरौ कृत्वा मध्यमा मध्यगेनुजे अनामिके तु सरले हस्त तद्वहिस्तर्जनीद्वयं दण्डाकारौ ततो दण्डाकारौ ततोऽङ्गुष्ठौ दण्डाकार ततोऽङ्गुष्ठौ मध्यमा नखदेशगौ मुद्रेशोन्मानी नामना क्लेदिनी सर्वयोषित। ये सर्व उन्मादिनी मुद्रा एवं निर्मित।
मुद्रा प्रकरणम् अपि ज्ञायते, मुद्राणां निर्माणः कथं क्रियते इत्यपि ज्ञायते, अस्य संग्रहश्लोकः अपि ज्ञायते। उन्मादिनी मुद्रा अस्यात् अनामिका युग्मम् अधः कृत्वा अंकुशाकृति सर्वमुद्रावणी विद्रावणी मुद्रायाः एव अस्य अंकुशाकृतिः कृत्वा ये सर्वविद्रावणी जाता, सर्वविद्राविण्याः अंकुशाकृतिः तर्जनीं कृत्वा सर्वमहांकुशा इति नामधेया मुद्रा। इयं महांकुशा मुद्रा सर्वकार्यार्थ साधिनी। सव्यं दक्षिणदेशेषु सव्यं भवति वाम, सव्यं दक्षिणदेशे तु सव्यं दक्षिणदेशः, सव्यं दक्षिणदेशे तु दक्षिणं सव्यदेशतः बाहुं कृत्वा हस्तौ परिवर्त्य च कनिष्ठा नामिके देवी युक्त्या तेन क्रमेण तु तर्जनीभ्याम् एवं भवति सर्वखेचरी। सर्वखेचरी सर्वोर्धम अभिमध्यम। खेचरी नाम मुद्रा सर्वोत्तमा प्रिये रचितेयं महादेवी सर्वतेजोपहारिणी बद्धये वैतया देवी दृश्यते साधकोत्तमः। यः खेचरी मुद्रां जानाति स एव साधकेषु उत्तमतमः भवति। योगिनी सर्ववृन्देषु जगत्प्राकारसन्निभः डाकिनी रागिनी वृन्दे लाकिनी काकिनी गणेश काकिनी हाकिनी विस्तु ध्यातेयं परमेश्वरी। ये मुद्रा खेचरी मुद्राया बहुमाहात्म्यं वर्तते। एतया ज्ञातया देवी योगिनी न भवेत् प्रियः यतः समयमुद्रेयं सर्वासां परिकीर्तितः। सर्वासां समयमुद्रा खेचरी नाम मुद्रा भवति। प्रयतो वापि यत्नपूर्वकम् अयत्नपूर्वकं शुचौ देशे तवासितो अशुचि देशे उच्छिष्टो वा शुचिर्भूत्वा भुञ्जानो मैथुने रतः स्त्री प्रसंगे कुर्वाणः शुचिः भूत्वा उच्छिष्टः यद्वा शुचिः शुद्धः भूत्वा मुद्रायाः परमा मध्यमाङ्गुल्यो परिवर्त्य क्रमेण तु पार्थिवे स्थानिके युक्त्वा सद्यः खेचरतां व्रजेत्। एनम् अस्य कस्य देशकाल और परिस्थिति इत्यादि यतो हि आकाशः भवति। खे नाम आकाशः, आकाशः सर्वव्यापकः भवति। आकाशस्य सर्वव्यापकत्वे सति ये एनां मुद्रां निर्माय सः साधकः सर्वव्यापकः भवति। एतां बद्ध्वा महायोगी खे गतिं प्रतिपद्यते। तंत्र सद्भावेपि परिवृत्य करौ स्पृष्टौ अर्धचंद्राकृति प्रिये तर्जनी अंगुष्ठ युगलम युगपत् कारयेत् ततः अधः कनिष्ठिका मध्यमे विनियोजयेत् तथैव कुटिले युज्ये सर्वाधस्तादनामिके बीजमुद्रेयमचिरात् सर्वसिद्धि प्रवर्तते। बीजमुद्रा इति नाम भवति। मध्यमे कुटिलाकार स्तर्जन्युपरि संस्थिते अनामिका मध्यगते तथैव हि कनिष्ठिके सर्वा एकत्र संयोज्य अंगुष्ठ परिपीडितः। मध्यमे कुटिलाकार तर्जन्योपरि संस्थिते अनामिका गते तथैव हि कनिष्ठिके सर्वा एकत्र संयोज्य अंगुष्ठ परिपीडिता। एषा तु प्रथमा मुद्रा योनिमुद्रा। प्रथमा मुद्रा योनिमुद्रा एव आसीत्। योनिमुद्रा एवं निर्मीयते। योनिमुद्रा ज्ञायते सर्वेभ्यः। योनिमुद्रा प्रथमत्वात् सर्वयोनित्वात् योनिमुद्रा। इदानीं योनिमुद्राया मुद्राणां वर्णनं कृत्वा मुद्राणां बीजाक्षराणि अपि भवन्ति। ईश्वर उवाच शृणु देवी महाज्ञानं सर्वज्ञानोत्तमं परं येनानुष्ठितमात्रेण भवाब्धौ न निवर्जति।
त्रिपुरा परमा शक्ति राज्या जातादितः प्रिये स्थूल सूक्ष्म विभेदेन त्रैलोक्योत्पत्ति मातृका। कबलीकृत निःशेष तत्वग्राम स्वरूपिणी अस्यां परिणतायां तु न कश्चित् परयिष्यते। इदानीम् एकाक्षरस्य वर्णनम् अस्ति। परो हि शक्तिरहितः शक्तः कर्तुं न किंचन शक्तस्तु परमेशानि शक्त्या युक्तो यदा भवेत्। शक्त्या विना शिवे सूक्ष्मे नाम धाम न विद्यते ज्ञाते नापि महेशानि शर्म कर्म न किंचन। ध्यानाव अवष्टंभ काले तु नरतिर्नमन स्थितिः भविष्य परमा परमार्गान्तः सूक्ष्माकार स्वरूपिणी कबलीकृत निःशेषा बीजांकुरतया स्थिता। वामा शिखा शिवा तथा ज्येष्ठा वामाशिख तथो ज्येष्ठा सिंगाटकारतांगता रौद्री तु परमेशानी जगदग्रसन रूपिणी और जगदग्रसन रूपिणी शक्तिरेकैव परमेश्वरी त्रिपुरा त्रिविधा देवी ब्रह्म विष्णु स्वरूपिणी स्वरूपिणी। अत्र त्रिपुरा इत्यस्य वर्णनं श्वः भविष्यति। प्रतिभिज्ञापयति महादेशिका शिव परमाशक्तिरिति रेखा इति अनचकं यत् परम ज्योति सर्वप्राणी हृदय स्थितम् इच्छा कुंडलिनी तास्य तस्य तेजो नाद समुद्भव इत्यादि अस्य व्याख्या श्वः भविष्यति। इदानीं समयः मया यस्य वेदोपनिषत्